आम्। स्क्रीन् दृश्यते किल? हरि ओम्। आम् आम् दृश्यते। अस्तु। प्रारम्भं कुर्मः। मङ्गलं करोमि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्, संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन्नात्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम राष्ट्रं विश्वगुरुं पुनः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। नमस्काराः सर्वेभ्यः। अद्यतन अस्माकं विशेषं सत्रमस्ति। तस्य विषयः छन्दः इति, अनुष्टुप् छन्दः। तत्र कः छन्दः किं भवति इति प्रथमं तस्य परिचयादिकं ज्ञात्वा अग्रे वयं गच्छामः। छन्दः इति ध्वनिः सम्यक् आगच्छति किल? आम् आम् आगच्छति सर् महोदय। छन्दः इति छन्दस् इति नपुंसकलिङ्गं शब्दः अस्ति। अपरम् अस्ति वृत्तं। छन्दः अथवा वृत्तं समानं। छन्दसः परिचयः किञ्चित् पश्यामः। श्लोकस्य बन्धनं यस्मिन् कुर्मः अथवा यस्मिन् क्रियते तत् भवति छन्दः इति। इत्युक्ते श्लोक की रचना जिसमें की जाती है उसे छंद कहा जाता है। छन्दस्य प्रकारद्वयं भवति। इत्युक्ते वार्णिकं तथा मात्रिकम्। अत्र यस्मिन् अक्षराणां गणना द्वारा छन्द निर्धारणं भवति। इत्युक्ते अक्षरं भवति, तस्य गणना क्रियते, तदा छन्दसः तथा यस्मिन् क्रियते तत् वार्णिकं छन्दः, या तथा अपरं भवति मात्रिकम्। इत्युक्ते मात्राणां गणना भवति। एतत् सामान्यपरिचयः। यदि अवगमनं न भवति चेत् चिन्ता मास्तु, अग्रे भविष्यति। छन्दः प्रकारकम् अत्र भवति, द्विप्रकारकं भवति, वैदिकं लौकिकम् इति। केवलेषु वेदेषु एव प्रयोगः भवति। तानि छन्दांसि भवन्ति वैदिकानि। लौकिकसाहित्ये एव येषां प्रयोगः भवति ते लौकिकानि छन्दांसि इति। अद्य अस्माकं यत् छन्दः अस्ति तस्य नाम अनुष्टुप् इति। वस्तुतः अनुष्टुप् इत्यस्य उपयोगः तु वेदेषु अपि भवति, लौकिकसाहित्ये अपि भवति। तस्मात् एतस्य विभागः द्विषु एव भवति तत्र। अनन्तरं किञ्चित् ज्ञास्यामः। छन्दोबद्धं यद् भवति तत् पद्यं श्लोकः इति नाम्ना ज्ञायते। इत्युक्ते पूर्वं वयं पठितवन्तः, यस्मिन् बन्धः क्रियते तत् छन्दः भवति। छन्दोबद्धः कृतः अस्ति, तस्य नाम श्लोकः अथवा पद्यम् एवं भवति। यथा वयं मन्त्र इति वदामः, श्लोकः तथैव। यथा सुभाषितानि भवन्ति अथवा किमपि अन्यत्, तत्सर्वं पद्यं तथा श्लोक इति। पद्यम् इत्युक्ते यस्य गानं कर्तुं शक्नुमः। गद्यं भवति, तत्र गद्यं किञ्चित् भिन्नं भवति। गद्यमिति तस्य पठनं क्रियते, तत्र गानादिकं न भवति। पद्यम् इत्युक्ते छन्दोबद्धम् अस्ति, इत्युक्ते लयबद्धः अस्ति एवमपि वक्तुं शक्नुमः। तत्र श्लोकः अथवा पद्यमिति नाम।
आम् परन्तु अनुष्टुप् इति यः छन्दः भवति यत् छन्दः भवति तत् इत्युक्ते छन्दसमूहस्य नाम अस्ति अनुष्टुप् अनुष्टुप् एकं विशिष्टं छन्दः नास्ति अपि तु समूहस्य नाम भवति अनुष्टुप् इति एकं वृत्तं न अपि तु बहूनां वृत्तानां जातिः समूहः वर्तते अनुष्टुप् इति किं भवति चेत् येषु प्रत्येकं पादे अष्टपदानि भवन्ति तानि सर्वाणि अनुष्टुप् छन्दसि भवन्ति इत्युक्ते श्लोकस्य अथवा मंत्रस्य 4 पादाः भवन्ति उसके 4 भाग होते हैं चारों भागों में यदि 8-8 अक्षर हों तो उनको अनुष्टुप् छंद के अंदर आते हैं अंतर्गत आते हैं 4 भागाः भवन्ति चतुर्षु भागेषु यदि 8 अक्षराणि सन्ति चेत् तानि सर्वाणि अनुष्टुप् छन्दसः प्रकारे आगच्छन्ति इत्युक्ते एतस्य संस्कृतसाहित्ये 200 ऊर्ध्वं 56 प्रभेदाः सन्ति 256 षड्पञ्चाशदधिक 200 प्रभेदाः सन्ति एतस्य इत्युक्ते बहु बृहन् समूहः अस्ति विशालः समूहः अस्ति परन्तु अद्य यस्य छन्दसः विषये वयं पठामः तस्य नाम श्लोक इति पूर्वं पठितम् एकं श्लोक इति भवति यत् पद्यम् इत्युक्ते छन्दोबद्धम् अस्ति तत्रापि श्लोक तथा च श्लोक इति अनुष्टुप् छन्दसः कश्चन प्रकारः तस्य नाम अपि श्लोक एक श्लोक होता है जो छंदोबद्ध है उसको भी श्लोक कहा जाता है और अनुष्टुप् छंद के एक प्रकार का नाम भी श्लोक है यदि अवगमनं न भवति कृपया पृच्छन्तु मध्ये अपि प्रष्टुं शक्नुवन्ति आम् अग्रे गच्छामः छन्दसाम् मम प्रश्नः अस्ति श्लोकः पद्यम् अस्ति आम् परन्तु अहं चिन्तयामि श्लोकं पद्यसमूहः अस्ति वा न तत् भवान् यद् वदति तत् पादं भवति महोदय पद्यं न भवति ओके तत् पा इति दीर्घ भवति तत् पादं भवति अत्र पद्यम् अस्ति इति ओके पद्य पङ्क्ति अस्ति न पङ्क्ति तु एका पङ्क्तिः भवति पद्यम् इत्युक्ते पूर्णश्लोक पूर्णमन्त्रः अस्ति तस्मिन् मन्त्रे 2 पङ्क्तौ भवितुम् अर्हतः अथवा 4 अपि भवितुम् अर्हतः 4 अपि भवितुम् अर्हतः एवं परन्तु एकस्य श्लोकस्य 4 भागः क्रियते अथवा मन्त्रस्य एकः भागः अत्र पश्यतु अत्र एतस्य श्लोकस्य 4 भागाः सन्ति एकः भागः द्वितीयः तृतीयः चतुर्थः एषः भागः अस्ति एतस्य नाम पाद इति उच्यते परन्तु पूर्णम् अस्ति एतस्य नाम पद्यम् ओके इदानीं स्पष्टमस्ति धन्यवादः आमाम् श्लोकः इति अपि ध्यातव्यम् श्लोकः इति पद्यस्य अपरं नाम अपि अस्ति तथा च अनुष्टुप् छन्दसि आगच्छति कश्चन प्रकारः छन्दसः अथवा कश्चन प्रकारः अपि अस्ति यतोहि अनुष्टुप् इति छन्दसमूहः जातिः तस्य नाम अस्ति जिन छंदों के प्रत्येक पाद में 8 अक्षर होते हैं वे सभी अनुष्टुप् छंद के अंतर्गत आते हैं येषु मंत्रेषु 8 पादाः भवन्ति प्रत्येकं पादे 8 अक्षराणि भवन्ति प्रत्येकं पादे तानि सर्वाणि अनुष्टुप् छन्दसि अंतर्भवन्ति अवगतः किल श्लोकः एषः आम् अत्र पदानि इत्युक्ते अक्षराणि अस्ति वा आमाम् अत्र पदानि इति अक्षराणि सत्यम् अवगतम् एषः श्लोकः कः तथा
एषः श्लोकः कः इति अर्थ भेदः कः इति ज्ञातः किल? स्पष्टता अस्ति? अत्र स्पष्टता भवेत्। अहं यदि प्रश्नः चेत् पुनः पृच्छन्तु। पीयूष महोदय, आम एक प्रश्न था मुझे। कभी भी अक्षर ये इंग्लिश में सिलेबल बोलते हैं छंद में, तो वो समझ में नहीं आता है। अक्षर कैसे गिना जाता है? मतलब जैसे ये वर्ण होता है ना, क, तो उदाहरण के तौर पे अगर वर्णिकम लें तो उसमें कितने अक्षर होंगे? तद् अग्रे वदिष्यामि महोदय, अग्रे आगमिष्यति तत्। आम् पीयूष महोदय, नमो नमः। आम्, पद्यं श्लोकः इत्यस्य अन्तरं किं भवति? पद्यं तथा श्लोकः इति समानः अस्ति। आम्। तथा अत्र यः श्लोकः लिखितः अस्ति, एषः श्लोकः अनुष्टुप् छन्दसः एकः प्रकारः अस्ति। सः श्लोकः भगवद्गीता छन्दस् अनुष्टुप् छन्दः मुख्यत्वेन। सत्यं सत्यं, मुख्यरूपेण अनुष्टुप् छन्दः अस्ति। इतोपि यदि अहम् अग्रे यदा गमिष्यामि स्पष्टता भविष्यति। पर्याप्तः समयः अस्ति। यावन्ति प्रश्नानि भवन्तः प्रष्टुम् इच्छन्ति तावन्ति पृच्छन्तु, तेन शङ्का निवारणं भविष्यति। यतोहि अधुना शङ्का भवेत् चेत् अग्रे अवगमनं क्लिष्टकरं भविष्यति। अस्तु, अधुना अनुष्टुप् छन्दस अहं केवलं परिचयार्थम् एतत् सर्वं वदामि, एवं नास्ति स्मरणमेव कर्तव्यम्। वदामि हिन्द्याम् एकवारं विवरणं करोमि अहम्। छंदोबद्ध जो भी पद्य होते हैं अथवा मंत्र होते हैं उनको पद्य भी कहते हैं, श्लोक भी कहते हैं। इसे हम कहते हैं उदाहरण के रूप में भगवत गीता का पहले अध्याय का पहला श्लोक है धर्म क्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः, अथवा भगवत गीता के पहले अध्याय का पहला पद्य है धर्म क्षेत्रे कुरुक्षेत्रे इति। अधुना पद्य किम श्लोकः किम कः इति अवगतः किल? अनन्तरम् आगच्छति श्लोक। अत्र श्लोकः, अत्र विसर्गः भवेत्, अनुचितं लिखितवान्। एषः श्लोकः अस्ति अनुष्टुप् छंद होता है। अनुष्टुप् छंद के अंतर कई प्रकार के अहं लिखितवान् अत्र 256 प्रभेदाः सन्ति। 1 2 3 4 एवं बहवः प्रभेदाः सन्ति। सभी प्रभेदों के लक्षण भी भिन्न होते हैं। उन 256 प्रभेदों में से एक प्रकार का प्रभेद है श्लोक, इसका भी नाम श्लोक है। और जो पद्य होते हैं इनका भी नाम श्लोक होता है। अवगतम अधुना महोदय? अवगतम्। अस्तु अस्तु, आम्, वयम् अग्रे गच्छामः। इदानीं पर्यन्तं यत् पठितं तत्र प्रश्नः स्यात् चेत् पृच्छन्तु, नो चेत् कथं छन्दसः पठनं क्रियते इति वयं ज्ञास्यामः। भगवद्गीता अनुष्टुप् त्रिष्टुप् द्वे अपि अस्ति वा? अनुष्टुप् अस्ति, तत्र त्रिष्टुप् अपि अस्ति। सत्यं, त्रिष्टुप् पश्यतु, अनुष्टुप् यथा भवति तथैव त्रिष्टुप् भवति। त्रिष्टुप् इति एकः छन्दः एकं छन्दः नास्ति, अपि तु छन्दसां समूहः अस्ति। त्रिष्टुप् छन्दसि इन्द्रवज्र आगच्छति, उपेन्द्रवज्र आगच्छति, उपजातिः आगच्छति, एवं बहूनि छन्दांसि तत्र आगच्छन्ति। तत्र अधिकं न प्रविशन्तु, कथं पठनं क्रियते, कथं ज्ञायते। यतोहि एषः एतत् अनुष्टुप् छन्दः अस्ति, बहु सरलम् अस्ति। यदा अद्य कक्षा पूर्णा भविष्यति भवन्तः सर्वे अपि ज्ञातुम् अर्हन्ति कथं श्लोकनिर्माणं कर्तव्यं चेत् स्वयमेव श्लोकं निर्मातुं शक्नुवन्ति, भवन्तः शक्ष्यन्ति। आम्, अग्रे चिह्नम् इत्युक्ते यदा श्लोकस्य अथवा
कस्यापि मन्त्रस्य पठनं क्रियते, पद्यस्य पठनं क्रियते, तत्र छन्दः कः अस्ति, किम् अस्ति छन्दः अथवा वृत्तं किम् अस्ति, तस्य ज्ञानं चिह्नेन भवति। अहं पूर्वम् उक्तवान् वार्णिकं तथा मात्रिकम् एवं द्विविध भवति, द्विविधा तस्य भागः भेदः क्रियते। तत्र चिह्नं भवति गुरुः कः लघुः कः, तस्य ज्ञानं कथं क्रियते। अत्र पश्यन्तु, गुरु इत्यस्य कृते चिह्नद्वयम्, एकमस्ति एवं गुरु, गुरोः कृते वदामि, एषः द्वितीयः अस्ति एवं गुरुः कृते। यदि लेखितुम् इच्छन्ति चेत् लिखन्तु अपि। अधुना अत्र पश्यन्तु, गुरुः कृते अवग्रहचिह्नः यथा भवति तथा एस् अपि वक्तुं शक्नुमः, परन्तु अवग्रहचिह्नः यथा भवति तथा एषः डैश् इति उच्यते। किमपि एतत् चिह्नम् एवम्, एषः एतत् एतत्, एते द्वे चिह्ने गुरुः कृते उपयुज्येते। अनन्तरं लघुः अस्ति, लघुः कृते एकम् एवमस्ति तथा एवमस्ति। एतयोः द्वयोः उपयोगः लघुः कृते भवति, एतयोः द्वयोः उपयोगः गुरुः कृते भवति। अस्तु, अधुना कथं वयं ज्ञातुं शक्नुमः कः शब्दः गुरुः अस्ति, कः शब्दः लघुः अस्ति इति कथं। तत्र एकः श्लोकः, एकं श्लोकः अथवा पद्यमस्ति। सानुस्वारश्च दीर्घश्च विसर्गश्च गुरुर्भवेत् वर्णसंयोगपूर्वश्च तथा पदान्ते गोपि वा। एवम् इत्युक्ते सा अनुस्वारः, अनुस्वारसहितः अस्ति कोऽपि शब्दः चेत् गुरुः भवति। दीर्घः इत्युक्ते शब्दः दीर्घः अस्ति चेत् गुरुः भवति। विसर्गः अस्ति, तस्य तेन शब्देन सह विसर्गः अस्ति चेत् सः शब्दः अपि गुरुः भवति। अनन्तरं वर्णसंयोगपूर्वश्च कोऽपि शब्दः अस्ति, चिन्तयन्तु, र शब्दः अस्ति, र शब्दः तु लघुः अस्ति, परन्तु एतस्य अग्रे संयुक्ताक्षरः कोऽपि अस्ति, संयुक्तवर्णः अस्ति चेत् अत्र लिखितम् अस्ति वर्णसंयोगपूर्वश्च। अत्र वर्णानां संयोगः अस्ति, वर्णयोः संयोगः, पूर्वश्च तस्य पूर्वम् इत्युक्ते तस्मात् पूर्वं यः शब्दः अस्ति सः अपि गुरुः भवति। एतस्य अत्र ह्य एवं हकारः अर्धः अस्ति, हकारः अत्र आगच्छति, अत्र सम्मिलितः भवति, तस्मात् कारणात् अत्र एषः अपि गुरुः भवति। वर्णसंयोगपूर्वश्च, वर्णानां संयोगः अत्र दृश्यते, तस्मात् पूर्वः यः शब्दः सः शब्दः अपि गुरुः भवति। अन्ते अस्ति तथा पदान्ते गोपि वा। ग इति गुरुः कृते छन्दशास्त्रे ग इति गुरु कृते तथा ल इति लघु कृते उपयुज्यते। पदान्ते गोपि वा, शब्दस्य अथवा पद्यस्य अन्तः अस्ति, पंक्त्याः अन्ते अस्ति, अन्ते यदि लघुः शब्दः अस्ति चेत् तस्य वयं विकल्पेन गुरुरूपेण अपि तस्य उपयोगं कर्तुं शक्नुमः। अधुना अहम् एतस्य इतोपि अधिकं विवरणं करोमि। पश्यतु, सानुस्वारश्च एषः शब्दः अस्ति कम् इति, अत्र अनुस्वारः वर्तते, तस्मात् कारणात् एषः शब्दः गुरुः भविष्यति चेत् एतस्य कृते चिह्नं किम् अस्ति इति, एषः अथवा एतत् अथवा एतत्। अधुना यदि कम् इति लिख्यते चेत् तस्य कृते चिह्नम् आगमिष्यति, अवग्रहचिह्नम् अथवा एतत् एवम्। अनन्तरमस्ति दीर्घश्च। दीर्घः कः कः भवति? आ इति अस्ति, दीर्घम् अस्ति। इ इति दीर्घ इकारः, कु उ दीर्घ उकार इत्युक्ते का की कु के कै को कौ एते शब्दाः दीर्घाः भवन्ति। अत्र एकः इतोपि भवेत्,
इत्युक्ते क्री एवम् उच्यते। अहं लिखितुं विस्मृतवान्। एवं क्री भवति खलु, ऋकारस्य दीर्घऋकारः भवति, सः अपि गुरुः भवति। अनन्तरम् अस्ति विसर्गश्च। विसर्गः अस्ति चेत् सः शब्दः अपि गुरुः भवति। अत्र कः इति अस्ति, तस्मात् गुरुः भवति। वर्णसंयोगपूर्वश्च, पश्यन्तु अत्र क इति अस्ति, क इति लघुः शब्दः अस्ति, परन्तु अग्रे किम्, अग्रे कः शब्दः अस्ति, श्च इति संयोगः अस्ति, तस्मात् कारणात् एषः क शब्दः अपि गुरुः भविष्यति। एतस्य इतोपि वयं पश्यामः। अत्र, अधुना अत्र इति शब्दस्य कथम् अस्ति, अकारः अस्ति प्लस् अर्धतकारः अस्ति, अनन्तरं र अस्ति चेत् अत्र किम् अस्ति, अग्रे वर्णसंयोगः अस्ति। अ इति तु लघुः शब्दः, परन्तु अग्रे वर्णसंयोगः अस्ति, तस्मात् त अत्र आगमिष्यति, अ इति दीर्घः भविष्यति। एवमेव अत्र सर्वत्र, अधुना र प्रथमम् आगच्छति, सर्व व इति अनन्तरम् आगच्छति, तस्मात् कारणात् र स इत्यनेन सह आगच्छति चेत् स शब्दः यद्यपि अत्र लघुः अस्ति, परन्तु अग्रे वर्णसंयोगः अस्ति, तस्मात् कारणात् स इति शब्दः अपि गुरुः भविष्यति। एवमेव अत्र व त्र अस्ति, अत्र यथा अत्र आसीत् वत्र इत्युक्ते त तथा र अस्ति चेत् यद्यपि वकारः लघुः अस्ति, तथापि दीर्घः भविष्यति। एवमेव उत्तम, अत्र तकारः अत्र गच्छति चेत् ऊकारः दीर्घः भवति। अत्र मकारेण सह विसर्गः अस्ति, अत्र आसीत् खलु विसर्गश्च, तस्मात् कारणात् मकारः अपि दीर्घः भविष्यति। अत्र अद्य, अद्य मध्ये किम् अस्ति, अकार अस्ति, अर्धदकारः तथा य एवम् अस्ति चेत् अत्र वर्णसंयोगः अस्ति एतयोः द्वयोः, यत् दकारः अत्र आगच्छति, तस्मात् कारणात् अ इति अपि दीर्घः भविष्यति। अवगतः कुत्र कुत्र दीर्घः भवति, कुत्र कुत्र लघुः? महोदय एका शङ्का अस्मि। आम्, यत्र कुत्र संयुक्ताक्षर अस्ति तत्र पूर्ववर्णः दीर्घः भवति, किन्तु आम्, संयुक्ताक्षरस्य किं तत्र? आम्, बहु सम्यक्। यदि संयुक्ताक्षरः स्वयमेव दीर्घः, पश्यतु एषः शब्दः अस्ति अद्य, अहं पुनः लिखामि। अहम् उक्तवान् खलु, संयुक्ताक्षरस्य अर्ध अक्षरः यः प्रथमः अक्षरः अर्धः यः अस्ति, सः तु पूर्वक्षरेण सह गच्छति, इत्युक्ते अकारः तु दीर्घः अभवत्, परन्तु अवशिष्टः कः अस्ति, यकारः अवशिष्टः। यकारः यदि स्वयं दीर्घः अस्ति चेत् दीर्घः भविष्यति, नो चेत् गुरुः लघुः भविष्यति। अवगतम्? आम् आम् महोदय। अद्य किं किम्? अद्य अत्र य इति लघु अस्ति, लघु अस्ति चेत् लघु भविष्यति, यदि गुरुः भवति चेत् गुरुः भविष्यति। यथा पश्यतु, अत्र पश्यतु, सर्वत्र, अत्र रकारः सकारस्य उपरि गच्छति चेत् वकारः तु लघुः अभवत्, परन्तु अग्रे अपि संयुक्ताक्षरः अस्ति चेत् तस्य एतस्य उपरि आगच्छति चेत् वकारः अपि दीर्घः भविष्यति, परन्तु अन्ते तकारः अस्ति, सः लघुः अस्ति, तस्मात् लघुः भविष्यति। यदि अन्ते एवं भवति अथवा तौ भवति, एवं किमपि भवति चेत् स्वयमेव दीर्घः शब्दः अस्ति, तस्मात् एषः शब्दः अपि दीर्घः भविष्यति। अवगतम्? महोदय। आम्, अधुना एतस्मिन् विषये गुरुः कः भवति? आम्, लघुः, अहं लघु न उक्तवान्, लघु इति चिह्नं तु उक्तं,
परन्तु लघुः इति सामान्य ह्रस्वस्वराः ये भवन्ति, यथा अ अस्ति, इ अस्ति, उकारः एवम् आगच्छति, एवं ह्रस्वस्वराः सन्ति, तत्र लघुः अथवा एकाक्षरः अस्ति। अधुना अनुस्वार नास्ति, विसर्ग नास्ति, अग्रे संयुक्तवर्णः अपि नास्ति चेत् लघुः एव शब्दः भविष्यति इति। की अस्ति अधुना? एषः शब्दः गुरुः अस्ति वा लघुः अस्ति? लघु अस्ति। लघु अस्ति सर। लघु अस्ति, यतोहि ह्रस्व इकारः अस्ति, ह्रस्व इकार अस्ति चेत्। आम्। अधुना सम्यक् अवगतं खलु कः शब्दः गुरुः भवति, कः शब्दः लघुः भवति? सर्वत्र शब्दे त्रयो अपि गुरु भवति अस्ति न खलु? न, सर्वत्र शब्दे स इति गुरुः भविष्यति यतोहि रकारः अत्र आगच्छति, व इति गुरु भविष्यति यतोहि तकार अत्र आगच्छति, परन्तु तकार वकारस्य उपरि आगच्छति चेत् अत्र क्षम्यतां रकार अन्ते रकारः तिष्ठति चेत् रकारः तु एकाकी अस्ति चेत् लघुः भवति। अवगतम्? न। एकनिमिषं पुनः स अस्ति प्लस् र प्लस् व अस्ति। अधुना सर्व इति अभवत् चेत् रकारः तु स इत्यस्य उपरि गच्छति, तस्मात् स इति तु दीर्घः अभवत्। अग्रे किं लिखितमस्ति चेत् अनन्तरम् अस्ति व त्र, क्षम्यताम्, त्र इति किम् अस्ति? अर्धतकारः तथा अर्धतकारः तथा रकार। अधुना तकारः तु वकारस्य उपरि आगच्छति चेत् वकारः अपि दीर्घः भवति। अग्रे अन्ते कः अवशिष्टः? रकारः अथवा रेफः अवशिष्टः चेत् एतस्य उपरि यदि चिन्तयतु, यदि दीर्घ स्वरः भवति एतेन सह, यथा की, रु, रे, रौ एवं किमपि भवति चेत् एषः अपि दीर्घः भवति, परन्तु अत्र नास्ति, तस्मात् कारणात् एषः लघुः अस्ति। अवगतम्? अवगतम्। आम्, जिशिबे महोदय, भवान् किमपि पृच्छति स्म? पदान्ते अन्तिम अक्षरं लघुः अथवा गुरुः भवेत् विकल्पिकारूपेण। आम्, चिन्तयेत् अन्ते शब्दः अस्ति कश्चन इति, इत्युक्ते अग्रे पङ्क्ति समाप्ता भवति। अधुना भवान् इच्छति यत् एषः गुरुः शब्दः भवेत् मम छन्दसः पूर्णार्थम्, परन्तु अत्र तु लघुः अस्ति चेत् वयं विकल्पेन एतत् गुरुरूपेण स्वीकर्तुं शक्नुमः। एतस्य पदान्ते गोपि वा अस्ति खलु, वा इत्यस्य विकल्पेन अस्ति। गः अपि वा इत्युक्ते गुरुः विकल्पेन भवितुं शक्नोति, एवम् अर्थः अस्य। ओके, अन्तिम स्वरः लघुः गुरु अस्ति चेत् स्वयमेव गुरुः चिन्तयतु, एवम् अस्ति चेत् समस्या एव नास्ति तदा तु। परन्तु गुरुः अस्ति चेत् लघु न स्वीकर्तुं शक्नुमः। लघु अस्ति चेत् गुरु भवितुम् अर्हति। आम्, सम्यक्। विपरीतरीत्या न भवति, न शक्यते। पश्यतु अत्र किम् अस्ति? गोपि वा, गः अपि भवितुम् अर्हति इत्युक्ते यदि लघुः अस्ति चेत् गुरुः अपि भवितुम् अर्हति। एवं नास्ति यत् गुरुः अस्ति चेत् लघुः अपि भवितुम् अर्हति। भेदः अवगतः? न, पुनर्वदतु कृपया। आमाम्, वदतु न भवान् महोदय। आमाम्, पदान्ते गोपि वा इत्युक्ते पदस्य अन्ते गुरुः भवितुम् अर्हति विकल्पेन। चिन्तयतु, पदे अस्ति न शब्दः अस्ति,
अधुना न शब्द तु लघुः अस्ति, परन्तु वयम् इच्छामः यत् एषः शब्दः गुरु भवतु, यतोहि अस्माकं छन्दसः पूर्णं न भवति चेत् गुरुरूपेण वयं विकल्पेन स्वीकर्तुं शक्नुमः। परन्तु यदि शब्दः पूर्वमेव गुरुः अस्ति चेत् लघुरूपेण स्वीकर्तुं न शक्नुमः। एषः नियमः। इत्युक्ते वन् वे ट्रैक् अस्ति तत्र। महोदय, इत्युक्ते यदि पदे सप्ताक्षर अस्ति तथा पदं पूर्णं न भवति चेत् अन्तिम अक्षरे गुरु कर्तुं शक्नुमः। न, सप्ताक्षर इति मा गणयतु कृपया। तत्र गणाः भवन्ति, छन्दसः गणाः भवन्ति, यगण मगण रगण एवं तेषां भिन्न भिन्न अर्थः भवति। परन्तु भवति यद् वदति यत् सप्ताक्षर अस्ति अष्ट कर्तुम् एवं न, तत्र अन्येषु छन्देषु भवति। परन्तु यदि आवश्यकता अस्ति चेत् गुरुरूपेण स्वीकर्तुं शक्नुमः। अनुष्टुप् छन्दसि एतस्य आवश्यकता नास्ति। अन्तिमशब्दस्य गुरु इत्यस्य आवश्यकता नास्ति चेत्, यदि प्राथमिक स्तरे एतत् आवश्यकं नास्ति ज्ञातुं, यदि अवगमनं न भवति चिन्ता मास्तु, अग्रे भविष्यति। महोदय, वर्ण और अक्षर में क्या डिफरेंस है? और जैसे ये पद्य या श्लोक में वो क्वार्टर होता है 25%, तो उसका लिमिट कैसे डिसाइड करते हैं? जैसे अभी गीता का श्लोक है समवेता युयुत्सव, तो वहां पे कैसे हम डिटरमिन करेंगे 25% की बाउंड्री कहाँ है? समान उनका भाग किया जाता है। जितने अक्षर हैं प्रायः इवन सम संख्या ही होती है, उनका 4 हिस्सों में भाग किया जाता है। जैसे अनुष्टुप छंद है, इसमें 32 द्वात्रिंशत् अक्षराणि भवन्ति अनुष्टुप छन्दसि चेत् 4 भागाः क्रियन्ते, 8 8 8 8 एवं 4 भागाः भवन्ति। तस्य नाम भवति पादम् इति। एतत् तथा अक्षरः तथा वर्णः इति समानः भवति, तत्र भेदः नास्ति। अक्षर वर्ण समान भवति यदा वयं ये एतस्य लें तो उसमें वर्ण और अक्षर कौन सा होगा? जैसे एतस्य ये जो शब्द है। न अवगतं महोदय, पुनः पृच्छतु। भवतः प्रश्नं न अवगतवान् अहम्। महोदय, मम प्रश्नः अस्ति, यदा एक सिंगल वर्ड लें, जैसे यहाँ ऊपर लाइन में एतस्य 256 प्रभेदाः सन्ति, तो अगर एतस्य खाली शब्द लें तो उसमें वर्ण अक्षर क्या हैं? मतलब क्या अलग अलग कितने हैं अक्षर? हाँ, कितने हैं वो? एतस्य इति एतस्य शब्दः अस्ति। यदि अक्षर तथा वर्ण इत्यस्य विषये ज्ञातुम् इच्छति, अक्षर इत्युक्ते न क्षरः इत्युक्ते यस्य त्रोटनम् अग्रे कर्तुं न शक्नुमः, तथा अक्षरः भवति। तत्र भिन्नः विषयः भवेत्। अत्र पश्यतु, ए इति एकः अक्षरः अस्ति, एकम् अक्षरम् अस्ति, त इति एकं, तथा य इति एकम्। अर्धाक्षरः भवति, तस्य गणना न क्रियते छन्दसु इति सर्वे ध्यानं, छन्दसि तस्य गणना न क्रियते, ध्यानं ददतु कृपया। यतोहि अत्र संयुक्ताक्षरः अस्ति अथवा संयुक्तवर्णः अस्ति। एतस्य स इति अस्ति, अत्र गमिष्यति चेत् एतस्मिन् शब्दे ए त य इति त्रयः एव अक्षराणि, त्रीणि एव अक्षराणि अथवा त्रयः एव वर्णाः सन्ति। अवगतं महोदय? त्रीणि अक्षराणि? आम्, त्रीणि एव सन्ति एतस्य। धन्यवादः। एतस्य इति शब्दे त्रीणि एव अक्षराणि। महोदय, अनुष्टुप् छन्दे लास्ट वर्ड लघु अपि चलति? आम्, धन्यवाद। तत् पादः भवति, पादस्य अन्तिमवर्णः
लघुः भवतु अथवा गुरुः भवतु तत्र समस्या नास्ति, अग्रे आगमिष्यति। अनुष्टुप् छन्दसः लक्षणं किम् इति वयम् अग्रे गास्यामः। धन्यवादः। आम्, धन्यवादः। अत्र एषः श्लोकः अवगतः अथवा अत्र किमपि प्रश्नः अस्ति चेत्, कोऽपि प्रश्नः अस्ति चेत् पृच्छन्तु, नो चेत् वयम् अग्रे यास्यामः। अस्तु महोदय, एतत् श्लोक मध्ये यदास्ति पदान्ते गोपी वा, यदा तथा एक कवि अस्ति, उसको कवि महोदय को एक छंदबद्ध कविता रचनी है, तो उस छंद में अगर वैसा कन्वेंशन है लघु लघु गुरु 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 लघु, तो उस जगह पे विकल्प के तौर पे लघु को गुरु माना जा सकता है। हाँ, लघु को गुरु माना जा सकता है, परंतु केवल अंतिम अक्षर के लिए, पंक्ति के अथवा पद के अंतिम अक्षर के लिए ही वो मान्य है। मध्य में कहीं मान्य नहीं होगा, केवल अंतिम अक्षर, पद्य के अंतिम अक्षर के लिए। जो भी वो काव्य पढ़ रहा है तो उसको पता है कि मेजॉरिटी वो काव्य उस छंद में रचा गया है, इसलिए वो मान लेगा कि ऐसा हुआ है। ना, ऐसा है तो ये तो नियम ही है। आप इसको वैकल्पिक रूप से ले सकते हैं कि यदि लघु है तो उसको अंतिम पद के अंत में यदि लघु है, परंतु आपका जो छंद है, आप जिस छंद में निर्माण कर रहे हैं उसमें अंतिम शब्द गुरु चाहिए, तो आप विकल्प के रूप में ले सकते हैं। उसको लघु को गुरु गिन सकते हैं, है वो लघु परंतु उसको गिन गुरु सकते हैं। ऐसी एक वैकल्पिक व्यवस्था है। परंतु अनुष्टुप् छंद यद् वयम् अधुना पठामः तत्र एतस्य आवश्यकता नास्ति। यदि अवगमनं न भवति चेत् चिन्ता मास्तु, यदा भवान् अग्रे छन्दसां विषये पठिष्यति। जैसे वो जो छंद होते हैं शार्द, विक्रूल, क्रीडित और अलग अलग शार्दूल, विक्रीडितम, वृत्ति छंद जो होते हैं, उनमें ये रूल एप्लीकेबल है। अनुष्टुप में आवश्यकता नहीं है। अनुष्टुप में आवश्यकता नहीं है। अनुष्टुप के जो अंतिम पद का अंतिम अक्षर है वो गुरु हो अथवा लघु हो, उससे अनुष्टुप छंद पे कोई प्रभाव नहीं पड़ेगा। यदि प्रभाव पड़ता है अन्य छंदों में तो लघु का गुरु ले सकते हैं, ये उसमें व्यवस्था है। ये जो श्लोक है, यह श्लोक केवल अनुष्टुप छंद के लिए नहीं है। ये तो है कि कौन सा शब्द गुरु होता है और उसका गुरु कहाँ कौन से शब्द के लिए गुरु अपन बोल सकते हैं, उसके लिए यह श्लोक है। ये जनरल परिभाषा सामान्य श्लोक, रूल श्लोक। सत्यम एतस्य पाठनं करोमि, यतोहि गुरुः कः शब्दः भवति इति अवगमनं भवेत् अस्माकं, तस्मात् कारणात्। आम्, धन्यवादाः। अग्रे अधुना आगच्छति अनुष्टुप् छन्दसः लक्षणम् इति किं भवति। प्रत्येकं छन्दः भवति, तस्य लक्षणं भवति। लक्षणम् इति लक्षणं वयम् अवगच्छामः। इत्युक्ते कथं जानीमः वयं यत् एतत् छन्दः अनुष्टुप् छन्दः अथवा शार्दूल विक्रीडितं, बहूनि छन्दांसि सन्ति। कः छन्दः, किं छन्दः अस्ति इति कथं जानीमः, तस्य कृते लक्षणं भवति। लक्षणे किं किम् उच्यते, यदि तदनुसारेण एव सः शब्दः भवति, क्षम्यतां, सः श्लोकः भवति, तदा तस्मिन् छन्दसि सः श्लोकः निबद्धः अस्ति इति ज्ञातुं शक्नुमः। यदि लक्षण उस श्लोक पर, उस पद्य पर कार्य करता है पूर्ण रूप से, तो हम यह जान सकते हैं कि वह श्लोक उस छंद में है। एतस्मात् कारणात् लक्षणं किम् इति जानीमः। अत्र अनुष्टुप् छन्दसः लक्षणम् अस्ति श्लोके षष्ठं गुरु ज्ञेयं सर्वत्र लघु पंचमं द्विचतुष्पादयोर्ह्रस्वं सप्तमं दीर्घमन्ययोः इति। तथा एकम् इतोपि लक्षणं समानमेव अस्ति, परन्तु भिन्नरूपेण लिखितम् अस्ति। पंचमं लघु सर्वत्र सप्तमं द्विचतुर्थयोः गुरु षष्ठं च पादानां
चतुर्णां स्यादनुष्टुभिः। अधुना एतस्य अवगमनं कुर्मः। श्लोके षष्ठं गुरु ज्ञेयम् इत्युक्ते यः यत् पद्यमस्ति, यः श्लोकः अस्ति, अत्र अहम् उक्तवान् किल श्लोक इति अनुष्टुप् छन्दसः कश्चन प्रकारः, तस्मात् अत्र उच्यते श्लोके षष्ठं गुरु ज्ञेयम् इत्युक्ते श्लोक इस प्रकार के छंद में श्लोक एतस्मिन् छन्दसि षष्ठम अक्षरम् अस्ति, तत् गुरु भवति। ज्ञेयम् इत्युक्ते जानीयात्, जानातु एवं। श्लोके षष्ठम गुरु ज्ञेयम्, श्लोके प्रत्येकं पादे षष्ठम अक्षरं गुरु भवति। सर्वत्र लघु पंचमं, सर्वेषु पादेषु पंचमम् अक्षरं भवति, तत् लघु भवति। द्विचतुष्पादयोः इत्युक्ते चत्वारः पादाः भवन्ति। प्रथमः पादः, द्वितीयः पादः, तृतीयः पादः तथा चतुर्थः पादः। एवं द्विचतुष्पादयोः ह्रस्वं, द्विचतुष्पादयोः सप्तमम् अक्षरम् अस्ति, तत् ह्रस्वं भवति। दीर्घम् अन्ययोः इत्युक्ते प्रथम तथा तृतीयः पादः अस्ति, तयोः दीर्घं भवति अक्षरम् इति। अधुना एषः तु मन्त्रः अथवा पद्यम् अस्ति एतत्। एवमेव एतस्मिन् अपि तदेव लिखितम् अस्ति। कथं कार्यं करोति इति अधुना वयं पश्यामः। अत्र एतत् गत पृष्ठस्य कृते आसीत्, अत्र लिखितं, क्षम्यताम्। आम्, श्लोके षष्ठं गुरु ज्ञेयम्। पश्यतु, अत्र चत्वारः पादाः सन्ति। एकः, प्रथमः, द्वितीयः, तृतीयः, चतुर्थः। अधुना गणना कथं भवति इति अहं वदामि। प्रथमम् एकं, द्वे, त्रीणि, चत्वारि, पञ्च, षट्, सप्त, अष्ट। अहं पूर्वमेव उक्तवान् अष्टाक्षराणि भवन्ति अनुष्टुप् छन्दसि। पश्यन्तु, अत्र प्रत्येकं पादे अष्टपदानि भवन्ति चेत् प्रथमः पादः अस्ति। एकं, द्वे, त्रीणि, चत्वारि, पञ्च, षट्, सप्त, अष्ट, अष्टपादाः सन्ति। अधुना लक्षणं किं वदति? श्लोके षष्ठं गुरु ज्ञेयम्। सम्पूर्ण श्लोके षष्ठम् अक्षरमस्ति, तत् गुरु भवति। गणयामः। एकं, द्वे, त्रीणि, चत्वारि, पञ्च। गु इति अस्ति। अत्र पश्यतु, ह्रस्व उकारः अस्ति। अग्रे संयुक्ताक्षरः अपि नास्ति, अनुस्वार नास्ति, विसर्ग नास्ति, तस्मात् एषः शब्दः लघुः भवति। अत्र पश्यामः, एकं, द्वे, त्रीणि, चत्वारि, पञ्च। अत्र घु इति अस्ति। अत्रापि सा एव प्रक्रिया चेत् घु इति लघुः शब्दः अस्ति। तृतीयपादे एकं, द्वे, त्रीणि, चत्वारि, पञ्च, द इति अस्ति। अत्रापि अनुस्वार, विसर्ग इत्यादिकं किमपि नास्ति चेत् लघुः भवति द इति। चतुर्थपादे एकं, द्वे, त्रीणि, चत्वारि, पञ्च। अधुना वदन्तु, ऋघ इति अस्ति। ऋघ गुरुः भवति वा लघुः भवति? लघुः। किमर्थम्? घ गुरु भवति। लघु। रकारुन्दी आदि रकार मेलनं भवति। दी। आम्, बहु सम्यक्। रकारः अस्ति, तस्य मेलनं दी इत्यनेन सह भवति। अनन्तरं घ इति अवशिष्टः भवति चेत् घ इति लघुः शब्दः। बहु सम्यक् महोदय। आम्, परन्तु दी गुरु अस्ति। दी तु गुरु अस्ति। तत्र चतुर्थः शब्दः अस्ति खलु। एकं, द्वे, त्रीणि, चत्वारि, दी इति चतुर्थः। श्लोके किं? सर्वत्र लघु पञ्चमम्, पञ्चमः अक्षरः, पञ्चमम् अक्षरं लघु भवति। घ इति पञ्चमः। र इति दी इत्यनेन सह गच्छति।
तथा घ इति लघुः भवति। अस्माभिः अत्र सर्वत्र लघुपञ्चमम् इति एतस्मिन् दृष्टम्। अग्रे अस्ति श्लोके षष्ठं गुरु ज्ञेयम् इत्युक्ते प्रत्येकं पादे षष्ठम् अक्षरं भवति, तत्र तत् अक्षरं गुरु भवति इत्युक्ते दीर्घः भवति। गणयामः 1 2 3 4 5 6। अधुना वदन्तु, गुरु अस्ति एषः शब्दः दीर्घः अस्ति अथवा लघुः अस्ति? दीर्घः। किमर्थं दीर्घः अस्ति? रयोग रु न, रु इति तु हर्ष्व अस्ति चेत् किमर्थं दीर्घः? आम्, बहु सम्यक्। अग्रे किमस्ति? अग्रे ज्ञ इति अस्ति, संयुक्ताक्षरः अस्ति। एतस्य निर्माणं कथं भवति? ज अर्धः भवति, अनन्तरं एवं ञकारः भवति चेत् जकारः इति रु इत्यनेन सह गच्छति, तस्मात् कारणात् रु इति अपि दीर्घः शब्दः भवति। अधुना अवगम्यते खलु सम्यक्? अस्तु, श्लोके षष्ठं गुरुज्ञेयम् अत्र भवत् 1 2 3 4 5 6। अत्र गुरु अस्ति लघु अस्ति? गुरु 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 अनन्तरं अनन्तरं संयुक्ताक्षरम् अस्ति, तस्य ज्ञ इति अस्ति। 5 इति प इत्यनेन सह गच्छति, तस्मात् गुरु भवति। सम्यक्। अत्र 1 2 3 4 5 6 योः इति अस्ति। पश्यन्तु, अत्र यो अस्ति, तथा च विसर्गः अपि अस्ति चेत् स्वयमेव दीर्घः भवति तत्र। अनन्तरम् अस्ति 1 2 3 4 5 6। अत्रापि अग्रे संयुक्ताक्षरम् अस्ति, तस्मात् म इति दीर्घः भवति। अग्रे किं लिखितम् अस्ति? द्विचतुष्पादयोः ह्रस्वं सप्तमम् इत्युक्ते द्वितीयः पादः अस्ति तथा चतुर्थः पादः अस्ति, तयोः पादयोः सप्तमम् अक्षरं भवति, तत् ह्रस्वं भवति। इत्युक्ते द्वितीये पादे तथा चतुर्थे पादे सप्तमम् अक्षरं भवति, तत् गुरुः भवति अथवा दीर्घः भवति। पश्यामः 1 2 3 4 5 6 7 च इति अस्ति। केवलं च अस्ति, अग्रे संयुक्ताक्षरं नास्ति, विसर्गः नास्ति, अनुस्वार अन्यत् किमपि नास्ति, तस्मात् कारणात् च इति लघुः भवति। अनन्तरं 1 2 अत्र उक्तं खलु द्विचतुष् इत्युक्ते द्वितीये पादे तथा चतुर्थे पादे चेत् एषः द्वितीयपादः, एषः चतुर्थः। 1 2 3 4 5 6 7। अत्र संयुक्ताक्षरं यद्यपि अस्ति तथापि न इति तु म इत्यनेन सह गतः, तस्मात् य इति अवशिष्टः। य इति अपि लघुः भवति। अत्र अवगतं किल? आम् महोदय। आम्। अग्रे अस्ति, अन्ते अस्ति दीर्घम् अन्ययोः इत्युक्ते द्वितीये तथा चतुर्थे पादे तु लघुः अस्ति, ह्रस्वम् अस्ति, दीर्घं भवति अन्ययोः। अन्ययोः इत्युक्ते अवशिष्टौ जो बचे हुए हैं, जो अवशिष्ट हैं, अवशिष्टौ पादौ स्तः, तयोः कृते दीर्घः भवति, सप्तमम् अक्षरं दीर्घं भवति। गणयामः 1 2 3 4 5 6 7। अत्र वयं दृष्टवन्तः ज इति रकारेण सह गत। अनन्तरं किम् अवशिष्टम् अस्ति? ञे इति, ञे एवं चेत् एतत्तु स्वयमेव दीर्घः अस्ति, तस्मात् कारणात् सप्तमः वर्णः दीर्घः भवति। अत्र 1 2 3 4 5 6
सप्त। आम वदन्तु। अत्र अस्ति ह्र। अत्र संयुक्ताक्षरः अस्ति। संयुक्ताक्षरः अस्ति चेत् एतस्य ह्र इति अस्ति। ह तु योः इति शब्दः अस्ति, तेन सह गतः चेत् अत्र किम् अवशिष्ट? र इति अवशिष्टम् अस्ति। अधुना दीर्घं भवति वा लघु भवति? दीर्घ अग्रे स्व इति इत्युक्ते तत्रापि किमस्ति? संयुक्ताक्षरम् अस्ति। आमा, तस्मात् कारणात् अत्रापि दीर्घं भवति। अधुना अवगतं खलु? श्लोके षष्ठं गुरुज्ञेयम् इत्युक्ते पद्यमस्ति, तस्मिन् षष्ठः प्रत्येकं पादे षष्ठः वर्णः अस्ति, सः सर्वदा गुरुः भवति। सर्वत्र लघु पञ्चमम्, चतुर्षु पादेषु पञ्चमः वर्णः अस्ति, सः लघुः भवति। अनन्तरं द्विचतुष्पादयोः ह्रीष्वं सप्तमं दीर्घमन्ययोः इत्युक्ते द्वितीयः पादः तथा चतुर्थः पादः, तस्य सप्तमम् अक्षरम् अस्ति, सप्तमः वर्णः अस्ति, सः सर्वदा लघुः भवति। द्विचतुष्पादयोः दीर्घम् अन्ययोः इत्युक्ते द्वौ अवशिष्टौ स्तः पादौ, एतयोः दीर्घं भवति चेत् एवं अनुष्ठुप् छन्दसः लक्षणमस्ति। अत्र वयं पश्यामः द्वितीयं लक्षणं यद् दत्तं समानमेव, भिन्नरूपेण एव लिखितं। तत्रापि एवमेव लिखितं। पञ्चमं लघु सर्वत्र, अत्र आसीत् सर्वत्र लघु पञ्चमं, पञ्चमं लघु सर्वत्र, सप्तमं द्विचतुर्थयोः इत्युक्ते लघु पञ्चमम् अस्ति, सर्वत्र लघु भवति, तथा सप्तमं द्विचतुर्थयोः लघु भवति। एवं गुरु षष्ठञ्च पादानाम् इति बहुवचनम् अस्ति, तस्मात् कारणात् सर्वेषु चतुर्णां पादानां गुरु भवति स्यात् अनुष्ठुभिः इत्युक्ते अनुष्ठुप् छन्दसि एवं भवति, यत्र पञ्चमम् अक्षरं लघु भवति, सप्तमम् अक्षरं द्विचतुर्थपादयोः तु ह्रस्वं भवति, तथा प्रथमद्वितीयपादयोः गुरुः भवति, तथा षष्ठम् अक्षरम् अस्ति, सर्वत्र गुरुः भवति। अधुना अवगतम्? अत्र प्रश्नः अस्ति वा कस्यचित्? एतत् श्लोकान् स्मरणीयम्, अनुष्टुप् छन्दनियमे भागे अवश्यं स्मरणीयम्। अत्र एवमपि लिखितवान्, पञ्चमः सर्वत्र लघुः भवति, वर्णः पञ्चमः वर्णः सर्वत्र लघुः भवति, षष्ठः सर्वत्र गुरुः भवति। सर्वत्र इत्युक्ते चतुर्षु पादेषु, चारों पाद जो होते हैं इनके भाग हैं, इन सभी में पांचवा अक्षर है वो लघु रहता है, छठा अक्षर गुरु रहता है। सप्तमः तस्य कृते प्रथम तृतीय पादे तु गुरु भवति इत्युक्ते प्रथमे तृतीय पादे गुरुः भवति, द्वितीये चतुर्थे पादे च लघुः भवति। एवं एषः अपि गत पृष्ठस्य। आम्, अत्र कस्यापि कस्यचित् प्रश्नः अस्ति वा? अत्र यद्यद् लिखितं तत्र कस्यापि किमपि कोऽपि प्रश्नः, अथवा इदानीं पर्यन्तं यत् किमपि पठितं तत्र किमपि प्रष्टुम् इच्छन्ति चेत् पृच्छन्तु, नो चेत् वयम् अग्रे सरामः। अस्तु, अन्ते अस्माकम् अभ्यासः भवति। अहम् एकमेकं जनम् आहूय तत्र अभ्यासं कारयिष्यामि, कथं वयं कर्तुं शक्नुमः, कथं ज्ञातुं शक्नुमः यत् यः दत्तः अस्ति, पद्यं दत्तम् अस्ति अथवा श्लोकः दत्तः अस्ति, सः अनुष्टुप् छन्दसि अस्ति अथवा नास्ति इति कथं ज्ञातुं शक्नुमः। आं, पूजा भगिनी अस्ति वा? आं भ्राता अस्मि, नमो नमः। नमस्कारः। अत्र एकमेकं जनम् आह्वयतु, एकं जनं एकपङ्क्त्याः वदिष्यति, केवलम् एकपङ्क्त्याः, यतोहि द्वयोः पङ्क्तयोः समानः भवति लक्षणं। प्रथमं भवती वक्तुम् इच्छति चेत् भवती वदतु। अहम् अन्ते वदामि भ्राता। अस्तु, अन्यं कमपि वदतु।
आम् जिसिपि महोदय अथवा अन्य कोऽपि? आम् क्षम्यताम्, किम् पुनर्वदतु, अहं न श्रुतवान्। अस्तु, अत्र महोदय अहम् अभ्यासार्थं केचन श्लोकान् लिखितवान्, काञ्चन श्लोकान् लिखितवान्। तत्र प्रथमपङ्क्तिः अस्ति एतस्य श्लोकस्य। अधुना भवान् वदतु, अनुष्टुप् छन्दसः यत् लक्षणम् इदानीं पठितं खलु श्लोके षष्ठं गुरुज्ञेयं, तत् अत्र अन्वेति अथवा न इति भवान् वदतु। प्रथमपादे भवति वा इति वदतु। ओके। बालशाली समप्नोति प्रतिष्ठं वैभवं भुवि। अधुना वदतु। ओके। गणयतु। लक्षण, या 1 2 3 पञ्चमक्षर सा अस्ति, लघु अस्ति, या लघु इति एवं। ओके। षष्टि मा गुरु अस्ति। आम् आम्, गुरु अस्ति, तत्र गुरु एवं भवति। सप्तम प्रथमे श्लोके गुरु, प्रथमे पदे गुरु भवेत्, या गुरु भवति, या सम्यक्। ओके। या अग्रिम पाद्यं पञ्चम 1 2 3 4 5 भा लघु अस्ति, लघु एवं भवति। या षष्टि अनुस्वार अस्ति, गुरु भवति। सम्यक्, एवं भवति। सप्तमी गुरु अस्ति, द्वितीया पदं, या सोरि या लघु अस्ति, भू, या लघु उकारः, या ह्रस्व उकारः, या। ओके, अवगतं किल? या अवगतं। कथं भवति? एषा एव अत्र द्वितीयपङ्क्तौ अपि एषा एव प्रक्रिया भवति महोदय। बहु सम्यक् महोदय। ओके, धन्यवादः। एकनिमेषं महोदय। एकवारं सर्वे लक्षणं लिखन्तु स्वपुस्तिकायाम्, अनन्तरम् अभ्यासं कुर्मः। तत्र वारं वारम् एतस्य दर्शनं न कर्तव्यं भवेत्। एतत् लिखन्तु, अनन्तरं वयम् अभ्यासं कुर्मः। वाचनमपि कुर्मः सम्यक् रूपेण, चेत् स्मरणं भवति। श्लोके षष्ठं गुरुज्ञेयं सर्वत्र लघुपञ्चमं, द्विचतुष्पादयोः ह्रस्वं, सप्तमं दीर्घमन्ययोः। एवम् अस्तु। आम्, अधुना कः का वा करोति? एकं कृत्वा। अधुना कोऽपि तु वदतु। मीना भगिनी वदतु। आम् आम्, न देवो विद्यते। न द्वितीयपङ्क्त्याः वदतु। एतस्य प्रक्षिपन्ते इति। प्रक्षिपन्ते हि 1 2 3 4 पञ्चम गुरु भवति। न पश्यतु, पञ्चम कथमासीत्? सर्वत्र लघु पञ्चमम्। श्लोके षष्ठ गुरु, सर्वत्र लघु। आम्, हि लघु भवति, दीर्घ भवति, षष्ठ। किमर्थम् अत्र दीर्घः किमर्थम् अस्ति? अनन्तरं संयुक्त अक्षर अस्ति, त्वा। बहु सम्यक्। एवं अत्र सप्तम प्रथमपादेन तृतीयपादे दीर्घ भवति। बहु सम्यक्, अत्र दीर्घः एवं भवति। चतुर्थपादे पञ्चमवर्ण श्रेष्ठा पञ्चम दीर्घ भवति। किमर्थम्? अत्र तु रकारः अस्ति उपरि।
रकार नीतो गच्छति निर् बहु सम्यक् इति भवति तरत् अनन्तरं ब लघु भवति ब लघु अभवत् तर अनन्तरं सप्तमयमो दीर्घ भवति द्विचतुष्टयः षष्ठ लघु भवति न पश्यतु श्लोके षष्ठं गुरु ज्ञेयम् भवती उक्तवती खलु पश्यतु 1 2 3 4 5 ब इति लघुः अभवत् अग्रे अस्ति ल इति गुरुः अस्ति अथवा लघुः अस्ति लघु अस्ति परन्तु श्लोके षष्ठं गुरु संयुक्त अक्षर भवति अतः ल गुरु भवति अनन्तरं सप्तम लघु भवति लघु सम्यक् महोदय बहु उत्तमम् धन्यवादः श्रुनि भगिनी वदतु कृपया महोदय द्वितीय श्लोक न देवो विद्यते काष्ठे न पाषाणे न मृण्मये एतत् 1 2 3 4 5 संयुक्ताक्षर लघु अस्ति किमर्थं द्य अस्ति किमर्थं लघु भवति द वि सह गच्छति सम्यक् लघुः अभवत् अनन्तरं षष्ठम् अक्षरं ते दीर्घमस्ति स्वमेव दीर्घमस्ति तदनन्तरं सप्तम अक्षरं एकं पदं दीर्घम् आवश्यकं प्रथमे पादे दीर्घम् प्रथमे पादे सप्तम अक्षरं दीर्घम् आवश्यकं दीर्घमस्ति सत्यम् आमां तथा च ष्ठ इति अस्ति अत्र ष इति का इत्यनेन सह गच्छति अत्रापि आम् महोदय अग्रे 1 2 3 4 5 इतोपि 5 अक्षरं लघु अस्ति सम्यक् 5 षष्ठम् अक्षरं दीर्घम् अस्ति अनन्तरं ण इति अर्धः सम्यक् सप्तम अक्षरं लघु अस्ति बहु सम्यक् आम् अग्रे अन्यः कोऽपि कर्तुम् इच्छति अनन्तरं अमरेश महोदय इच्छति चेत् सम्यक् नो चेत् चिन्ता मास्तु प्रयास करोमि आमां निश्चयेन भावेषु विद्यते देवस्तस्माद् भावे हि कारणम् भावो हि कारणम् तस्माद् भावे हि कारणम् भावो आमां तस्माद् भावो हि कारणम् भावेषु विद्यते पंचमम् अस्ति द्य अस्ति लघु संयुक्त अक्षर अस्ति चेत वी म्हणजे त्या वी के यहाँ द गया इसलिए ये द्य लघु अस्ति पंचम सम्यक् षष्ठ अस्ति ते स्वयमेव दीर्घ अस्ति तदनन्तर सप्तम अक्षर अपि गुरु दीर्घ अस्ति दे स्वयमेव सत्यम् तदनन्तरं चतुष्पादे पंचम अक्षरे गणयतु प्रथमं कुतः प्रारम्भः भवति देवस् 1 2 3 4 5 6 7 8 स
स अहम् उक्तवान् खलु अर्ध अक्षरं भवति तस्य गणना न भवति हा चेत् त इति इतः पूर्ण आरभ्य भवति आम् तस्मात् भावो पञ्च अस्ति दीर्घ स्वयमेव एकं त द्वितीय मा भा इति तृतीयः चतुर्थः वो पंचमः हि दीर्घ ह्रस्व अस्ति न हि इकारान्त अस्ति चेत् पञ्चम अक्षर दीर्घ भवेत् न न न इकारान्त अस्ति परन्तु हि अस्ति खलु हि अत्र ह्रस्व इकारः अस्ति यदि दीर्घ इकारः भवति चेत् गुरुः भवति नो चेत् तु लघुः अस्ति अत्र अपि लघु अस्ति आम् तत्र लक्षणे अपि अस्ति न सर्वत्र लघु पञ्चमम् इति आमां सर्वत्र लघु आम् क्षम्यतां पञ्चमम् इति लघु अस्ति तदनन्तरं षष्ठं का स्वयमेव दीर्घ अस्ति गुरु अस्ति सत्यं र सप्तमम् अस्ति लघु अस्ति सत्यं सम्यक् बहु सम्यक् अन्यः कोऽपि कर्तुम् इच्छति अथवा अग्रे गच्छामः अहं करोमि वा आम् निश्चयेन महोदय सुखार्थिनः कुतो विद्या नास्ति विद्यार्थिनः सुखम् अत्र पञ्चमाक्षर कु अस्ति लघु अस्ति षटक्षर तो दीर्घ अस्ति तथा सप्तम अक्षर प्रथमे पदे प्रथम पादे वि इत्युक्ते लघु गुरु अस्ति द्या संयुक्ताक्षर अस्ति द व सह गच्छति अतः गुरु अस्ति अग्रे एकं द्वे त्रीणि चत्वारि विद्यार्थी थी अत्र रफार रेफ आगच्छति विद्यार्थी पंचम लक्षणं किम् आसीत् लघु सर्वत्र लघु पञ्चमं चेत् र इति कुत्र गच्छति द्या इत्यनेन सह य सह गच्छति आम् य इत्यनेन सह गच्छति चेत् अन्ते किम् अवशिष्टः भवति थी ह्रस्व अस्ति अतः लघु अक्षर अस्ति षट् अक्षर न सुखं स अर्ध स हलन्त स न सह गच्छति अत्र गुरु अस्ति षट् अक्षर द्वितीये पादे लघु सप्ताक्षर सुखं लघु भवति बहु सम्यक् पश्यन्तु अत्र अष्टमः अक्षरः अस्ति ख परन्तु अन्ते मकारः अर्धः अस्ति तस्मात् म इति ख इत्यनेन सह गच्छति परन्तु आवश्यकता नास्ति तथापि वदामि यत् एवं मकारः भवति चेत् पूर्वशब्दः यः अस्ति तेन सह एव गच्छति अन्यः कोऽपि अस्ति कापि हरि ओम् वदति नेहा भगिनी अमरीश महोदय कोऽपि वदति वा अहं प्रयत्नं करोमि आम् महोदय सुखार्थे वा त्यजेत् विद्यां विद्यार्थे वा त्यजेत् सुखम् वदतु तृतीयपादे 1 2 3 4 5 युक्त अक्षर अस्ति त विहाय य लघु भवति सत्यं षष्ठम अक्षर अस्ति जे गुरु भवति आम् अनन्तरं वि सप्तम अक्षर अस्ति तदपि लघु भवति पुनः पश्यतु लक्षणं पश्यतु सप्तम क्षम्यतां गुरु भवति तृतीयपादे किमर्थम् अत्र गुरुः भवति
द्या तत्र अनन्तरम् अस्ति संयुक्त अक्षरः अस्ति। आम्, सम्यक्। अग्रे 1 2 3 4 5 पञ्चम पुनः य लघु भवति तत्र। एकनिमिषम्, स्क्रीन् दृश्यते? दृश्यते। आम्, सुषमा महोदय वदतु। हरि ओम्। अस्तु, हा, य लघु भवति, जे गुरु भवति, सप्तम अस्ति सु, तत् लघु भवति। सम्यक्, चतुर्थपादे। आमां, बहु उत्तमम्। अन्ये कोऽपि कर्तुम् इच्छति यदि, अथवा अग्रे गच्छामः वयम्? अग्रे गच्छामः। अस्तु महोदय। आम्, प्रायः पश्यन्तु, छन्दः किं भवति? वार्णिकं, मात्रिकं, वैदिकं, लौकिकम्, एवं सर्वं ज्ञातम्। अनन्तरम् अनुष्टुप् छन्दः भवति, तत्र अष्टपादानि प्रत्येकं पादे भवन्ति। अनुष्टुप् छन्दस्य बहवः प्रभेदाः सन्ति। अधुना यत् पठितम् अस्माभिः तत् श्लोक इति छन्दः। तस्य गुरुः। आम्, कक्षाया अनन्तरं यूट्यूब् चैनल मध्ये एक अपलोड भवितुम् अर्हति? आम्, वयं प्रयासं करिष्यामः महोदय, निश्चयेन। अथवा अहं भवन्तं वैयक्तिकं प्रेषयिष्यामि। धन्यवादः। गणे अपि अस्ति चेत् चलति न वा? गणे अपि आमां, प्रेषयिष्यामि। आम्, गुरुः कः शब्दः गुरुः भवति इत्यस्य कृते सानुस्वारश्च दीर्घश्च विसर्गश्च गुरुर्भवेत्, वर्णसंयोगपूर्वश्च तथा पदान्ते गोपि वा। एवम् एतत् सर्वं पठितम्। अग्रे भवति अनुष्टुप् छन्दसः लक्षणं किम्? श्लोके षष्ठं गुरुज्ञेयं, सर्वत्र लघुपञ्चमं, द्विचतुष्पादयोर्ह्रस्वं, सप्तमं दीर्घमन्ययोः। पञ्चमम् अक्षरं सर्वत्र लघु भवति। षष्ठः वर्णः सर्वत्र गुरुः भवति। सप्तमः प्रथमपादे तृतीयपादे गुरुः, द्वितीये चतुर्थे च लघुः भवति। अन्ते अभ्यासः कृतः। अधुना श्लोकनिर्माणं कथं कुर्मः वयं? किं किम् आवश्यकं? यद् भवन्तः चिन्तयन्ति यत् अहं स्वस्य श्लोकं लिखामि कमपि चेत् कथं लेखनीयम् इति पश्यामः। प्रथमं श्लोकलेखनसमये किं किं ध्यातव्यम् इति। सन्धिः सर्वत्र करणीयः एव एकः विषयः एषः। श्लोकनिर्माणे सन्धिः सर्वत्र करणीयः। ध्वनिः आगच्छति खलु? आम् महोदय। अस्तु। उपरि सन्धिः किम्? उपरि लिखितं न दृश्यते। न, अधुना तु सन्धिः इति एव लिखितवान् अहम्। अस्तु, तत् स्लैड् परिवर्तनं कृतं महोदय। सन्धिः न चिन्ता। सन्धिः सर्वत्र करणीयः, प्रथमः विषयः। द्वितीयः भवति कथं श्लोकनिर्माणं कुर्मः चेत् तस्य कृते कोऽपि विचारः अस्ति भवता। प्रश्नः अस्ति? किमपि पृच्छति वा कोऽपि? प्रथमतः पञ्चम षष्ठ अक्षरे दीर्घ लघु आवश्यकं स्तः। वयं ताभ्यां द्वाभ्याम् अक्षरभ्यां आरभ्यामः। न,
तथा आवश्यकं नास्ति। तत्र अहं तदेव वदामि कथं वयं कर्तुं शक्नुमः इति। चिन्तयन्तु, प्रथमं भवति श्लोकलेखनसमये सन्धिः सर्वत्र करणीयः। एतस्य वैकल्पिकं नास्ति यत् वयं कर्तुं शक्नुमः अथवा न। द्वितीयः विषयः भवति, भवन्तः यस्मिन् विषये श्लोकं लेखितुम् इच्छन्ति, चिन्तयन्तु कोऽपि विषयः भवद्भिः चितः, तत्र शब्दानां चयनं कुर्वन्तु। शब्दानि चित्वा अनन्तरं कथम् इतस्ततः कुर्मः, एतत् शब्दं तत्र नयामः इति पश्यन्तु। यथा अहम् उदाहरणेन अवगमयामि। एषः शब्दः अस्ति, एषः श्लोकः अस्ति, बलशाली समाप्नोति प्रतिष्ठां वैभवं भुवि, प्रक्षिपन्ते हि तत्त्वानि श्रेष्ठानि निर्बलस्य हि। एतमहं लिखितवान्। अत्र किमस्ति, प्रथमं तु शब्दानि चिन्वन्तु, शब्दानां चयनं कुर्वन्तु। अधुना पश्यन्तु, तत्र पञ्चमः अक्षरः लघु आगच्छति वा, षष्ठम् अक्षरं गुरु आगच्छति वा, एवं तत्र पश्यन्तु। यदि न आगच्छति चेत् परिवर्तनं कुर्वन्तु। इतस्ततः यथा प्रतिष्ठाम् अग्रे नयतु अथवा वैभवं पूर्वं नयन्तु, तथापि न भवति, किमपि करणेन तथापि न सिद्ध्यति चेत् तस्य किम् अन्यं शब्दं तत्र तस्मिन् स्थाने चिन्तयन्तु। यथा भुवि अस्ति, भुवि इत्यस्य स्थाने वयं लोके इति अपि लेखितुं शक्नुमः, परन्तु अत्र सप्तमम् अक्षरं लघु भवेत्, लोके इति दीर्घम् अस्ति चेत् न चलति। एवं अथवा वयम् एवमपि भुवि इत्यस्य स्थाने इह इत्यस्य एतदपि लेखितुं शक्नुमः। परन्तु यदि इह लिखामः चेत् पूर्वं वैभवम् अस्ति, तत्र म तथा इ भवति चेत् तत्र एवम् आगच्छति, वैभवमिति व इति इह वैभवमिह एवम् आगच्छति। अधुना पश्यन्तु, वैभवमिह षष्ठः एषः भवति, 1 2 3 4 5 षष्ठ। पूर्वं तु अत्र अनुस्वारः आसीत्, तस्मात् दीर्घः भवति एषः वर्णः, परन्तु अधुना इह इति सन्धिकरणेन एषः लघु अभवत् चेत् तदपि न चलति। एवं तत्र वारं वारं शब्दस्य परिवर्तनम् अथवा अन्य शब्दानां योजनं कृत्वा तत् एवं कुर्मः वयं। यथा प्रक्षिपन्ते हि तत्त्वानि। अधुना पश्यन्तु, हि यदि अहं प्रथमं वदामि, हि प्रक्षिपन्ते तत्त्वानि चेत् कथं भवति, 1 2 3 4 5, पञ्चमः ते आगच्छति, ते इति लघुः न भवति चेत् स्वीकर्तुं न शक्नुमः। एवं शब्दानाम् इतस्ततः करणं। पञ्चमः हि अस्ति न, आम् तत्तु अस्ति, अहम् उदाहरणेन वदामि। यदि अहं श्लोकं लिखामि, चिन्तयतु, मया हि इति प्रथमं लिखितं, परन्तु पञ्चमक्षरः तदा लघुः न भवति खलु। चेत् आम्, शब्दस्य इतस्ततः करणम् अथवा तस्य पर्यायः शब्दः अस्ति कोऽपि, तस्य चयनं कुर्वन्तु। एवं कृत्वा प्रथमवारं लिखामः, द्वितीयवारं लिखामः, तृतीयवारं लिखामः चेत् क्लेशः भवति। तत्र एकस्य श्लोकस्य लेखने बहु समयः गच्छति अथवा चिन्तनम् आवश्यकम्। अनन्तरं शनैः एवं भवति, भवन्तः एकं पादं वदन्ति, तत्र स्वयमेव ज्ञानं भवति यत् एतत् सम्यक् अस्ति अथवा नास्ति। तत्र गणना अपि आवश्यकी नास्ति यत् स इति लघु अस्ति, मा इति गुरु अस्ति, एवं तथा अभ्यासः भवति। तस्मात् कारणात् मम निवेदनम् अस्ति, सर्वे निश्चयेन प्रयासं कुर्वन्तु श्लोकं लेखितुं। यदि एवं लक्षणं तु ज्ञातमेव अस्माभिः, श्लोके षष्ठं गुरुज्ञेयम्, एतद् लक्षणं यत्र अन्वेति तत्र यदि लिखामः, तथा यदि लिखामः चेत् अनुष्टुप् छन्दसि अथवा श्लोक इति छन्दसि तत्र एतस्य निर्माणं भवति
स्वयमेव वयं कर्तुं शक्नुमः। तस्मात् पूर्वम् एतत् करणात् पूर्वं यथा अनुष्टुप् छन्दसः सरलानि श्लोकानि सन्ति, यथा भगवद्गीतायाः प्रथमः श्लोकः अस्ति, धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः। एवं तत् स्वीकरोतु, तत्र पश्यतु, धर्म क्षेत्रे कुरु, अत्र पञ्चमः शब्दः अस्ति, क्षम्यतां, वर्णः अस्ति कु इति चेत् लघुः अस्ति, कुरुक्षेत्रे चेत् गुरुः आगच्छति, अनन्तरं सप्तमः अपि गुरुः आगच्छति। एवं तत्र वारं वारं गणनां कुर्वन्तु सरलशब्दानां, सरलश्लोकानां। तत्र लक्षणस्य ध्यानं भवति, अनन्तरं लक्षणध्यानेन भवन्तः स्वयमेव श्लोकस्य निर्माणं कर्तुम् अर्हन्ति। अवगतः विषयः? अवगतम्। आम्, अधुना एतस्मिन् यत् किमपि अस्माभिः पठितं, प्रायः समयः अपि भवन् अस्ति। किमपि कोऽपि प्रश्नः चेत् निश्चयेन पृच्छन्तु, अथवा अभ्यासं कर्तुम् इच्छन्ति चेत् वदन्तु। 7-8 निमेषाः अवशिष्टाः सन्ति। मम मनसि आगच्छति महोदय, संस्कृत भाषे क्रियापद कर्ता कर्म कुत्रापि स्थापितुं शक्यते, अतः मात्रापि, अतः श्लोकः अपि कर्तुं सरलं भवति न? सरलमस्ति, अन्य भाषायाः अपेक्षया सत्यमस्ति एतत्। भवती वदतु, अहं विद्यालयं गच्छामि, विद्यालयम् अहं गच्छामि, अहं गच्छामि विद्यालयं, गच्छामि विद्यालयम् अहं, किमपि वदतु, अर्थः समानः। तस्मात् कारणात् श्लोककरणम् इति सरलमेव अस्ति। तथा किमपि आङ्ग्लभाषायाम् उच्यते खलु राकेट् सैन्स् इति, तथा किमपि नास्ति, बहु सरलमस्ति। महोदय एकमेकं कृत्वा पृच्छामि, भवती ललिता महोदय पृच्छतु। अतः अनुष्टुप् छन्दः कृते द्वितीय चतुर्थ पदाभ्याम् एव सप्तमं गणनीयं किल? आम्, द्विचतुष्पादयोः दीर्घं लघु भवति, सत्यम्। अन्य पदाभ्यां न गणनीयम्। तत्र सत्यं, भवती यदुक्तवती तृतीयं सत्यमेव, परन्तु पश्यतु, श्लोकेषु वर्णस्य प्रकारः द्वयमेव भवति। गुरुः भवति, क्षम्यतां, लघुः भवति अथवा गुरुः भवति। यदि श्लोके उक्तं यत् द्विचतुष्पादयोः लघुः, अत्र उक्तं खलु पञ्चमं लघु सर्वत्र, सप्तमं द्विचतुर्थयोः, द्विचतुर्थयोः लघुः अस्ति चेत् स्वयमेव प्रथम तृतीययोः गुरु भविष्यति, अन्य विकल्पः एव नास्ति खलु। अवगतम्? सम्यक् अवगतम्। आम्, सुनील महोदय अस्ति खलु, पृच्छति? महोदय, मेरा प्रश्न था, जैसे और छंदों में रचना करते हैं तो जैसे अवधानी होते हैं जो कर्नाटक और आंध्रा में, तो वो भी उस छंद के लक्षण के अनुसार ही ये होता है ना, वो सत्यम, वैसे सर्वासु भाषासु एवमेव भवति। किंतु अवधानी जो कर्नाटका और वहां पे हैं, वो संस्कृत में ही स्पॉन्टेनियसली उनको इतनी प्रैक्टिस होती है ना कि ऑन द स्पॉट वो उस छंद में अवधानी भवन्ति। सत्यं सत्यं महोदय, तत्र अभ्यासः तादृशः भवति यत् भवान् श्लोकं श्रुत्वा अपि वक्तुं शक्नोति, अत्र तत् छन्दः अस्ति। यथा कालिदासस्य विषये एका कथा आगच्छति। राजा भोजः, कस्यचित् प्रश्नः अस्ति चेत् वदन्तु, नो चेत् अहं कथाम् उक्त्वा समापयामि।
अहं मराठी व्याकरणे पठामि तत्र कोऽपि छन्दः अस्ति न, तत्र लगागा लगागा अत्र लगावली अस्ति, तत्र कोऽपि लगावली अस्ति संस्कृतभाषायां? लगागा मीन्स् ल गुरु ग ल लघु ग गुरु, तत्र अनुष्टुप्छन्दे कोऽपि लगावली अस्ति वा? तत्र यद् भवती वदति ल ग इति हिन्दी संस्कृते अपि अस्ति। ल इत्युक्ते लघुः, ल इति लघुः तथा ग इति गुरुः। तत्र नियमः कृते लगावली अस्ति, तत्र लगागा लगागा, तत्र अनुष्टुप्छन्दे कोऽपि लगावली अस्ति? अनुष्टुप् छन्दे नास्ति। अनुष्टुप् छन्दे केवलं अनुष्टुप् छन्दसि केवलं एतावदेव यत् पञ्चमः वर्णः लघुः, षष्ठः गुरुः, द्विचतुर्थयोः सप्तमः लघुः, प्रथम तृतीय गुरुः, एतदेव। परन्तु अन्यानि छन्दांसि सन्ति, तत्र भवति यद् भवती वदति तस्य न वक्तुम् इच्छामि, तत्र दीर्घः भवति विषयः। गणाः सन्ति, बहवः गणाः सन्ति, 8 अथवा 8 गणाः सन्ति। तत्र तेषां कृते एका ट्रिक् अपि एवम् उच्यते, यमाताराजभानसलगम् एवम् अस्ति। यगण मगण तगण रगण जगण भगण नगण सगण एवं प्रत्येकं छन्दसि तत्र एवं चलति। यथा इन्द्रवज्रा छन्दः अस्ति, इन्द्रवज्रा छन्दसः लक्षणमस्ति स्यादिन्द्रवज्रा यदि तौ जगौ गः इत्युक्ते स्याद् इन्द्रवज्रा यदि तौ इत्युक्ते तगणः द्विवारम् आगच्छति। जगौ इत्युक्ते जगणः आगच्छति। अनन्तरं गौ गः इत्युक्ते एकवारं गुरु, पुनः गः आगच्छति चेत् एकवारम् इत्युक्ते तगण द्विवारं, जगण एकवारं, गुरुः एकवारं, अनन्तरं पुनः गुरुः एकवारं। यद्वदति आगच्छति, सत्यमस्ति। परन्तु प्रथमम् अनुष्टुप् छन्दः यदि सरलमस्ति, तस्मात् एतत् अनन्तरं वयं यदा अग्रे जानीमः तदा स्वयमेव पठनं भविष्यति। आं महोदय, अस्तु, प्रश्नः नास्ति चेत् कथाम् उक्त्वा कथम् अभ्यासः भवति चेत् कथं कीदृश विद्वत्ता कीदृशी भवति इति। कालिदासस्य घटना अस्ति। राजा भोजः एकवारं तत्र अन्तिमं पादं वदति श्लोकस्य, ठन् ठठठं ठठठन् ठठं ठम् एवं। चेत् अधुना सर्वे वदन्ति एतस्य श्लोकनिर्माणं कथं। न, सत्यघटना अस्ति, सत्यं। चेत् अग्रिमदिवसे कालिदासः आगच्छति, सः पश्यति सर्वे दुःखिताः सन्ति, सर्वे यत्र मन्त्रिणः इत्यादिनः विद्वांसः सन्ति ते। कालिदासः पृच्छति किम् अभवत्, भोजः, सर्वे वदन्ति भोजराजः एवम् एवं कार्यं दत्तवान् चेत् कालिदासः तं पादं श्रुत्वा तत्क्षणे एव श्लोकस्य निर्माणं करोति। सः वदति, राजाभिषेके मदविद्वलायाः हस्ताच्युतो हेमघटो युवत्याः सोपानमार्गेषु करोति शब्दं ठन् ठठठं ठठठन् ठठं ठम् इत्युक्ते राजा कथामस्ति। आमामां, सत्यं, कथा अस्ति। भगवतः श्रीरामस्य राज्याभिषेकः चलति। एका महिला नदीतः जलम् आनयति, हेमघटो युवत्याः। हेमघट इत्युक्ते स्वर्णस्य घटः, स्वर्णघटेन जलम् आनयति। तत्र मदविद्वला इत्युक्ते बहु अतिप्रसन्ना अस्ति सा, चेत् सन्तुलनं स्थापयितुं न शक्नोति। तस्याः हस्तात् घटः च्युतः पतति चेत् सः घटः सोपानमार्गेषु करोति शब्दं। कथं शब्दं करोति? ठन् ठठठं ठठठन् ठठं ठम्। अन्ते ठम् इति आगच्छति, इत्युक्ते जलमध्ये निमग्नः भवति। सत्यम् उक्तवान् महोदय, अवधानिनः भवन्ति ते बहु सम्यक्, तेषाम् अभ्यासः भवति। ग्रुप् मध्ये परिशयतु कृपया कालिदासश्लोकः।
धन्यवादः। प्रेषयिष्यामि। अस्तु, महोदय, समापयामः। चम्पूकाव्ये मध्ये गद्य पद्य मिश्रण भवति। आम्, पद्यमिति लिखितं भवति कथारूपेण, गद्यमिति लिखितं भवति कथारूपेण, पद्यमिति श्लोकरूपेण। तो वहाँ छंद एक ही यूज होता है कि पोएट का पर्सनल प्रेफरेंस है कोई भी छंद न, में? तत्र छन्दसः उपयोगं तु केवलं पद्येषु भवति, गद्येषु न भवति। आम् आम्, अवगतवान्। मम प्रश्नः अस्ति, एक ही छंद कवि यूज करता है पूरे चंपू काव्य में कि संदर्भ अनुसार उसको तस्य वेरी इच्छा कर अनुसार भवति, इच्छा अनुसार? इच्छा अनुसार भवति। अहम कालिदास विषये लेक्चर श्रुतवान्। कुमार संभवे अपि एवरी सर्ग में डिफरेंट छंद यूज किया है कालिदास महाकवि ने। ये सत्य है? सत्यं सत्यं। धन्यवाद। चम्पूकाव्यम् इति। आम्, धन्यवादाः। समयः जातः अस्माकम्। अन्ये यदि कस्यचित् कोऽपि प्रश्नः भवति चेत् मां टेलिग्राम् मध्ये सन्देशं कृत्वा प्रष्टुमर्हन्ति। समापयामः। शान्तिमन्त्रं वदामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः।